उषा वा अश्वस्य मेध्यस्य शिरः सूर्यश्चक्षुर्वातः प्राणो व्याप्तमग्निर्वैश्वानरः संवत्सर आत्माश्वस्य मेध्यस्य द्यौस्पृष्ठमन्तरिक्षमुदरं पृथिवीपाजस्यन्दिशः पार्श्वे अवान्तरदिशः परिषवर्तवोऽङ्गानि मासाश्च अर्धमासाश्च पर्वाण्यहोरात्राणि प्रतिष्ठा नक्षत्राण्यस्थीनि नाभोमाग्रसान्योगध्यग्सिकता सिन्धवो गुदायकृच्चक्लो मानश्च पर्वता ओषधयश्च वनस्पतयश्च लोमान्युद्यन्पूर्वार्धोनिं लोचन् जघनार्धो यद्विजृम्भते यद्विद्योतते यद्विधूनुते तत्स्तनयति यन्मेहति तद्वर्षति वागेवास्य वाके अहर्वा अश्वं पुरस्तान्महिमान् वजायत तस्य पूर्वे समुद्रे योनिरात्रिरेणं पश्चान्महिमान् वजायत तस्यापरे समुद्रे योनिरेतौ वा अश्वं महिमानावभितः संबभूवतर्हयो भूत्वा देवानवहद्वा जीगन्धर्वानर्वासुरानश्वो मनुष्यान् समुद्र एवास्य बन्धुः समुद्रो योनिः नैवेह किञ्चनाग्र आसीन्मृत्यो नैवेदमावृतमासीदशनायाशनाया हि मृत्युस्तन्मनो कुरुतात्मन्वीष्यामिति सोऽर्चन्न च रक्तस्यार्चत आपो जायन्तार्चते वै मेकमभूदिति तदेवार्कस्यार्कत्वं कग्गेह वा अस्मै भवति य एवमेतदर् कस्यार्कत्वं वेदा आपो वा अर्कस्तद्यदपाज्ञेशर आसीत् तत्समहन्यत सा पृथिव्यभवत् तस्यामश्राम्यत्तस्य श्रान्तस्य तप्तस्य तेजो रसो निरवत्तताग्निः सत्रेधात्मानं व्यगुरुदादित्यं तृतीयं वायुं तृतीयज्ञे स एष प्राणस्त्रेधा विहितस्तस्य प्राचीदिक्षिरोऽसौ चासौ चेर्मावथास्य प्रतीचिदिक्पुच्छमसौ चासौ च सख्यौ दक्षिणा चोदीची च पार्श्वे द्योत्पृष्ठमन्तरिक्षमुदरमियमुरस्य एषोऽप्सुप्रति तिष्ठितो यत्र क्वचैति तदेव प्रतितिष्ठत्येवं विद्वान् सोकामयतद्वितीयो म आत्मा जायेतेति स मनसा वाचं मिथुनग्ने समभवदशनाया मृत्युस्तद्यद्रेत आसीत् स संवत्सरो भवन्नः पुरा ततः संवत्सर आसतमेतावन्तं कालमभिभः यावान् संवत्सरस्तमेतावतः कालस्य परस्तादशजत तञ्जातमभिव्यादधात् स भाणकरोत्सैव भागभवते स ऐक्षत यदि वा इममभिमग्नस्येकनीयोन्नं करिष्य इति स तया वाचा तेनात्मनेरग्ने सर्वमसृजत यदिदं किञ्चर्चो यजोज्ञे हि सामानि छन्दाज्ञेषि यज्ञान् प्रदाः पशून् स यद्यदेवासृजत तत्तदत्तुमध्रियत सर्वं वा अत्येति तदधितेरदिति त्वज्ञे सर्वस्य तस्यात्ता भवति सर्वमस्यान्नं भवति य एवमेतदधितेरदिति त्वं वेदा
सोकामयत भूयसा यज्ञेन भूयो यदेयेति सोऽश्राम्यत्स तपोतप्यत तस्य श्रान्तस्य तप्तस्य यशो वीर्यमुदक्रामत् प्राणा वै यशो वीर्यं तत्प्राणेषूत्क्रान्तेषु शरीरज्ञश्रयितुमध्रियत तस्य शरीर एव मन आसीत् सोकामयत मेध्यं मयि दग्धस्यादात्मन्व्यनेन स्यामिति ततोऽश्वः समभवद्यदश्वत्तन्मेध्यमभूदिति तदेवाश्वमेधस्याश्वमेधत्वमेषः वा अश्वमेधं वेद येनमेवं वेदतमनवरुद्धैवामन्यत तज्ञे संवत्सरस्य परस्तादात्मन आलभत पशून् देवताभ्यः प्रत्यौहत्तस्मात् सर्वदेवत्यं प्रोक्षितं प्राजापत्यमालभन्त एषः वा अश्वमेधो य एष तपति तस्य संवत्सर आत्मायमग्निरर्कस्तस्येमे लोका आत्मानस्तावेतावर्काश्वमेधौ सो पुनरेकैव देवता भवति मृत्युरेवाप पुनर्मृत्युं जयति नैनं मृत्युराप्नोति मृत्युरस्यात्मा भवत्येतासां देवतानामेको भवति वजाः प्राजापत्या देवाश्चासुराश्च ततः कामीयसा एव देवाज्यायसा असुरास्त एषु लोकेष्वस्पर्धन्त तेह देवा ऊचुर्हन्तासुरान् यज्ञ उद्गीथेनात्ययामेति एह वाचमोचुस्त्वन्न उद्गायेति तथेति तेभ्यो वा गुददायद्यो वाचि भोगस्तं देवेभ्य आगायद्यत्कल्याणं वदति तदात्मानेते विदुरनेन वैन उद्गात्रात्येष्यन्तीति तमभिद्रुत्य पात्मना विध्यन् स यः स वात्मा य देवेदमप्रतिरूपं वदति स एव सपा अथः प्राणमोचस्त्वन्न उद्गायेति तथेति तेभ्यः प्राण उदगायद्यः प्राणे भोगस्तं देवेभ्य आगायद्यत्कल्याणं जिघ्रति तदात्मानेते विदुरनेन वैन उद्गात्रात्येष्यन्तीति तमभिद्रुत्य पात्मना विध्यन् स यः स पात्मा देवेदमप्रतिरूपं जिघ्रति स एव स पात्मा अथः चक्षुरोचस्त्वन्न उद्गायेति तथेति तेभ्यश्चक्षुरुदगायद्यश्चक्षुषि भोगस्तं देवेभ्य आगायद्यत्कल्याणं पश्यति तदात्मानेते विदुरनेन वैन उद्गात्राद्येष्यम् तमभिद्रुत्य पात्मना विध्यन् स यः स पात्मा य देवेदमप्रतिरूपं पश्यति स एव स पात्मा अथः श्रोत्रमोचुस्त्वन्न उद्गायेति तथेति तेभ्यः श्रोत्रमुदगायद्यश्रोत्रे भोगस्तं देवेभ्य आगायद्यत्कल्याणज्ञे शृणोति तदात्मानेते विदुरनेन वैन उद्गात्रात्येष्यन्तीति तमभिद्रुत्य पात्मना विध्यन् स यः स पात्माय देवेदमप्रतिरूप उपग्ने शृणोति स एव स पात्मा अथः मन ऊचुस्त्वन्न उद्गायेति तथेति तेभ्यो मन उदगायद्यो मनसि भोगस्तं देवेभ्य आगायद्यत्कल्याणज्ञे सङ्कल्पयति तदात्मानेते विदुरनेन वैन उद्गात्रात्येष्यन्तीति तमभिद्रुत्य पात्मना विध्यन् स यः स पात्माय देवेदमप्रतिरूपग्ने कल्पयति स एव स पात्मैव मुखल्वेता देवताः पात्मभिरुपासृजन्नेव मेनाः पात्मना विध्यन्
अथ हे ममासन्यम् प्राणमोचस्त्वन्न उद्गायेति तथेति तेभ्ययेष प्राण उदगायत्ते विदुरनेन वैन उद्गात्रात्येष्यन्तीति तमभिद्रुत्य पाप्मना विव्यत्सन् स यथाश्मानमृत्वा लोष्टो विद्भग्ने सेतै भग्ने हैव विद्भग्ने समाना विश्वम् च विनेशुस्ततो देवा अभवन् परासुरा भवत्यात्मना परास्य द्विषन् भ्रातव्यो भवति य एवम् वेद ते हो जुह्वनुसो भूद्यो न इत्थमसक्तेत्यय मास्येन्तरिति सो यास्य आङ्गिलसोङ्ग्राणाग्निरसः सा वा एषा देवता दूर्नाम दूरग्रह्यस्या मृत्युर्दूरग्नेह वा अस्मात् मृत्युद्भवति य एवम् वेद सा वा एषा देवतैतासाम् देवतानाम् पाप्मानम् मृत्युमपहत्य यत्रासाम् दिशामन्तस्तद्गमयाञ्चकार तदासाम् पाप्मनो विन्यदधात्तस्मान्न जनमियान्नान्तमियान्ने पाप्मानम् मृत्युमन्ववायानीति सा वा एषा देवतैतासाम् देवतानाम् पाप्मानम् मृत्युमपहत्याथैना मृत्युमत्यवहते स वै वाचमेव प्रथमामत्यवहत् सा यदा मृत्युमत्यमुच्यतसो निरभवत्सो यमग्निः परेण मृत्युमतिक्रान्तो दीप्यते अथ प्राणमत्यवहत् स यदा मृत्युमत्यमुच्यत स वायुरभवत्सोऽयम् वायुः परेण मृत्युमतिक्रान्तः पवते अथ चक्षुरत्यवहत्तद्यदा मृत्युमत्यमुच्यत स आदित्यो भवत्सो सावादित्यः परेण मृत्युमतिक्रान्तस्तपति अथ श्रोत्रमत्यवहत्तद्यदा मृत्युमत्यमुच्यत तादिशो भवज्ञस्ता इमादिशः परेण मृत्युमतिक्रान्ताः अथ मनोत्यवहत्तद्यदा मृत्युमत्यमुच्यत स चन्द्रमा अभवत्सो चन्द्रः परेण मृत्युमतिक्रान्तो भात्ये भग्नेह वा येन मेषा देवता मृत्युमतिवहति य एवम् वेद अथात्मनेन्नाद्यमागायद्यद्धि किञ्चान्नमद्यते नेनैव तदद्यत इह प्रतिष्ठति ते देव अब्रुवन्ने तावद्वा इदग्ने सर्वं यदन्नं तदात्मन आगासीरनुनोऽस्मिन्नन्न आभजस्वेति ते वैमाभि संविशतेति तथेति तग्ने समन्तं परिण्यविशन्त तस्माद्यदनेनान्नमत्ति तेनैतास्तृप्यन्ते वग्ने हवा येन द्विस्वा अभिसंविशन्ति भक्ता स्वाना श्रेष्ठः पुर एता भवत्यन्नाद्योधिप्रतिनिय एवम् वेदयौहैवम् विदग्निस्वेषु प्रतिप्रतिर्बुभूषति न हैवारम् भार्येभ्यो भवत्यथ य एवैतमनुभवति यो वैतमनुभार्यान् बुभूषति स हैवारम् भार्येभ्यो भवति सो यास्य आङ्गिरसोऽङ्गानाग्नेरसः प्राणो वा अङ्गानाग्नेरसः प्राणो हि वा अङ्गानाग्नेरसस्तस्माद्यस्मात् कस्माच्चाङ्गात् प्राण उत्क्रामति तदेव चक्षुष्यत्येष हि वा अङ्गानाग्नेरसः एष उयेव बृहस्पतिर्वाग्वै बृहति तस्यायेष पतिस्तस्मादु बृहस्पतिः एष उयेव ब्रह्मणस्पतिर्वाग्वै ब्रह्म तस्यायेष पतिस्तस्मादु बृहस्पतिः
एष उयेव सामवाग्वै सामेष सा चामश्चेति तत्साम्नः सामत्वं यद्वेव समः पृषिणा समोमशकेन समो नागेन समयेभिस्त्रिभिर्लोकैः समोनेन सर्वेण तस्माद्वेव सामाश्नुते साम्नः सायुज्यज्ञे स लोकतां य एवमेतत्सामवेदा एष उवा उद्गीथः प्राणो वा उत्प्राणे नहीदग्ने सर्वमुत्तब्धं वागेव गीथोर्च गीथा चेति स उद्गीथः तद्धापि ब्रह्मदत्तश्चैकितानेयो राजानं भक्षयन्नुवाचायन्त्यस्य राजामोद्धानं विपातयताद्यदितो यास्य आङ्गिरसोऽन्येनो ददायदिति वाचा चह्येव सप्राणेन चो ददायदिति तस्य है तस्य साम्ना यस्वं वेद भवति हास्य स्वं तस्य वै स्वर एव स्वं तस्मादात्तिज्यं करिष्यन् वाचि स्वरमिच्छेत तया वाचा स्वरसम्पन्नयात्तिज्यं कुर्यात् तस्माद्यज्ञे स्वरवन्तं दिदृक्षन्त एवाथो यस्य स्वं भवति भवति हास्य स्वै य एवमेतत्साम्न स्वं वेदा तस्य हि तस्य साम्नो यः सुवर्णं वेद भवति हास्य सुवर्णं तस्य वै स्वर एव सुवर्णं भवति हास्य सुवर्णं यदेवमेतत्साम्नः सुवर्णं वेद तस्य हि तस्य साम्नो यः प्रतिष्ठां वेद प्रतिहतिष्ठति तस्य वै वागेव प्रतिष्ठा वाचिः खल्वेष एतत्प्राणः प्रतिष्ठितो गीयतेऽन्न इत्युहैक आहुः अथातः पवमानानामेवाभ्यारोहः स वै खलु प्रस्तोता सामप्रस्तौति स यत्र प्रस्तुयात् तदेतानि जपे दशतोमा सद्गमय तमसोमा ज्योतिर्गमय मृत्योर्मामृतङ्गमयेति स यदाहासतोमा सद्गमयेति मृत्युर्वा असत्सदमृतं मृत्योर्मामृतङ्गमयामृतं मा कुर्वि ेवै तदाह तमसोमा ज्योतिर्गमयेति मृत्युर्वै तमो ज्योतिरमृतं मृत्योन्मामृतङ्गमयामृतं मा कुर्वित्येवै तदाह मृत्योन्मामृतङ्गमयेति मात्रतिरोहितमिवास्त्यथयानीकराणि स्तोत्राणि तेष्वात्मनेन्नाद्यमागाये तस्मादु तेषु वरं वृणीतयं कामं कामयेतज्ञे स एष एवं विदुद्गाता मनेवा यजमानाय वायं कामं कामयते तमागायति तद्धैतल्लोकजिदेव न हैवालोक्यताया आशास्ति य एवमेतत्सामवेदा आत्मैवेदमग्र आसीत् पुरुषविधस्सोऽनुवीक्षणान्यदात्मनो पश्यत्सोऽहमस्मीत्यग्रे व्याहरत्ततोऽहन्नामाभवत्तस्मादप्येकर्ह्यामन्त्रितोऽहमयमित्येवाद्र उद्वाथान्यन्नाम प्रब्रूते यदस्य भवति स यत्पूर्वोऽस्मात् सर्वस्मात् सर्वान् पात्मन औषत्तस्मात् पुरुष ओषति ह वै सतंयोऽस्मात् पूर्वो बुभूषति य एवं वेद सोऽभिभेत्तस्मादेकाकी बिभेति सहायमीक्षाञ्चक्रेयन्मदन्यन्नास्ति कस्मान्निबिभेमीति तत एवास्य भयं वीयाय कस्माद्यभेष्यद्विजीयाद्वै भयं भवति स वै नैव रेमे तस्मादेकाकी न रमते सद्वितीयमैच्छत्सहैतावानास यथा स्त्रीपुमान्
गेसौ सम्परिष्वक्तो स इमामेवात्मानं द्वेधापातयत्ततः पतिश्च पत्नी चाभवताम् तस्मादिदमर्थबृगलमिव स्व इति हस्माह याज्ञवल्क्यस्तस्मादयमाकाशस्त्रिया पूर्यत एव ताग्ने समभवत्ततो मनुष्या अजायन्ता सोहेयमीक्षाञ्चक्रे कथम् नुमात्मन एव जनयित्वा सम्भवति हन्तति रोषा नीतिसा गौरभवदृषभ इतरस्ताज्ञे समेवाभवत्ततो गावो जायन्त बडबेतरा भवदश्वर्ष इतरो गद्दभीतरा लग्दभ इतरस्ताज्ञे समेवाभवत्तत एकशफमजायता जेतरा भवद् स्त इतरो विरितरामेष इतरस्ताज्ञे समेवाभवत्ततो या वयो जायन्तैवमेव यदिदम् किञ्च मिथुनमापि पीडिकाभ्यस्तत्सर्वमसृजता सो वेदहं वावसृष्टिरस्म्यहग्ने हीरग्ने सर्वमसृक्षीति ततः सृष्टिरभवत् सृष्ट्याग्ने हास्ये तस्यां भवति य एवं वेदा अथेत्यभ्यमन्थत्समुखाच्च योनेर्हस्ताभ्याञ्चाग्निमसृजत तस्मादे तदुभयमलोमकमन्तरतो लोमका हि योनिरन्तरतस्तद्यलिदमाहुरमीयजामीयदेत्येकैरम् देवमेतस्यैव सा विसृष्टिरेष उह्येव सर्वे देवा अथ यत्किञ्चेदमाद्रम् तद्रेतसो सृजत तदु सोम एतावद्वा इदग्ने सर्वमन्नं चैवान्नादश्च सोम एवान्नमग्निरन्नादस्यैषा ब्रह्मणोति सृष्टिर्यच्छेयसो देवा न सृजताथयन्मत्यः सन्नमृता न सृजत तस्मादतिसृष्टिरतिसृष्ट्याज्ञहास्ये तस्यां भवति य एवं वेदा तद्भेदन्तर्ह्यं व्याकृतमासीत् तन्नामरूपाभ्यामेवं व्याक्रियतासौ नामायमिदग्ने रूप इति तदिदमप्येतर्हि नामरूपाभ्यामेवं व्याक्रियते सौ नामायमिदग्ने रूप इति स एष इह प्रविष्ट आमकाग्रेभ्यो यथाक्षुरक्षुरधानेव हि तस्याद्विश्वम्भरो विश्वम्भरकुलायेतन्न पश्यन्त्यकृत्स्नो हि सप्राणन्नेव प्राणो नाम भवति वदन् वा पश्यग्निश्चक्षुशृण्वन् श्रोत्रम् मन्वानो मनस्तान्यस्यैतानि कर्मणामान्येव स योत एकैकमुपास्तेन स वेदा कृत्स्नो ह्येषोत एकैकेन भवत्यात्मेत्येवोपासी ह्येते सर्व एकम् भवन्ति तदेतत्पदनीयमस्य सर्वस्य यदयमात्मानेन ह्येतत् सर्वम् वेद यथाह वैपदेनानुविन्देवम् कीर्तिज्ञश्लोकम् विन्दते एवम् वेदा तदेतत् प्रेयः पुत्रात् प्रेयो वित्तात् प्रेयोऽन्यस्मात् सर्वस्मादन्तरतरयमात्मा सयोऽन्यमात्मनः प्रियम् ब्रुवाणम् ब्रूयात् प्रियज्ञरोत्स्यतीतीश्वरो ह तथैव स्यादात्मानमेव प्रियमुपासीत स यात्मानमेव प्रियमुपास्तेनहास्यप्रियम् प्रमायुकम् भवति तदाहुर्यद्ब्रह्म विद्यया सर्वम् भविष्यन्तो मनुष्या मन्यन्ते किमु तद्ब्रह्मा वेद्यस्मात् तत्सर्वमभवति।